अतः षट्पञ्चाशदर्गः प्रतिप्रयाणोत्पतनम्। ततस्तां सिंशुभामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दृष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तां सिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दृष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तं प्रस्थितं सीता वीक्षमाना पुनः पुनः भर्तृस्नेहान्वितं वाक्यम् अनुमन्तम् अपाक्षता। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तपरवीरज्ञ यशस्यस्ते बलोदयः। शरैश्चु शङ्कुलां कृत्वा लङ्कां परबलार्धनः। मां नयेद्यदि काकुत्सः तस्य सदृशं भवेत्। तद्यता तस्य विक्रान्तमनुरूपं महात्मनः भवेदाहवसूरस्य तथा त्वमुपपादय। ततर्थोपहितं वाक्यं प्रस्थितं येतुसंहितं निसंजानुमां तस्या वाक्यमुत्तरमब्रवीत्। क्षिप्रं येष्यति काकुत्स्थो हर्षप्रवै प्रवरैर्वृतः। यस्ते यदि विजित्यारीन् शोकं व्यपनयिष्यति एवमाश्वास वैदेहीमनुमान्मारुतात्मजः। गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत्। ततः स कविशार्दूलः स्वामी सन्दर्शनोत्सुकः। आरुरोहगिरिश्रेष्ठम् अरिष्टं मरिमर्दनः। तुङ्गपद्मगजुष्टाभिः नीलाभिर्वनराजिभिः सोत्तरीयमिवामम्भोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैशुभैः उन्मिषन्तमिवोद्धूतैः लोचनैरिव धातुभिः तोयौग विस्मनैर्मन्त्रैः प्रादीतमिव सर्वतः। प्रगीतमिव विस्पष्टैः नाना प्रस्रवनस्वनैः देवतारुभिरद्युच्चैः ऊर्ध्वबाहुमिव स्थितं प्रपात जलनिर्घोषैः प्राकृष्टमिव सर्वतः। वेपमानमिव श्यामैः गम्पमानैः शरद्गणैः वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षात् घोरैरासीविषोत्तमैः। निहारकृतगम्भीरैः ध्यायन्तमिव गह्वरैः मेघपादपदिभैः पादैः प्रक्रान्तमिव सर्वतः। दृम्बमानामिवाकाशे शिखरैरभ्रमालिभिः कूडैश्च बहुधाकीर्णैः शोभितं बहुकन्दरैः सालतालाश्वकर्णैश्च वंशैश्च बहुभिर्वृतम्। लतावितानैर्विदतैः पुष्पद्भिरङ्कृतं नानामृगगणाकीर्णं धातुनिष्यन्तभूषितं बहुप्रस्रवनोपेतं शिलासञ्जयसङ्कटं महर्षियक्षगन्धर्वकिन्नरोरगसेवितं लतापादपसंवादं सिंहादुषितकन्दनं व्याघ्रसङ्गसमाकीर्णं स्वादुमूलपलोदकं तमारुरोगहनुमान्पर्वतं प्लवगोत्तमः। रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्तारम्येषु गिरिशानुषु सघोषा समसीर्यन्तशिलाश्चूर्णीकृताष्टतः। कृतमारुग्यशैलेन्द्रं व्यवर्धतमहाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवनाम्बसः। अधिरुग्यततो वीरः पर्वतं भवनात्मजः। ततश्च सागरं भीमं मीनोरगनिषेवितम् समारुतिवाकाशं मारुतस्यात्मसम्भवः। प्रभेदे अरिशार्दूलो दक्षिणादुत्तरां दिशं सतदा पीडितस्तेन कपिना पर्वतोत्तमः। राजगतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैतशिखरैः पदद्भिरभिचद्रुमैः। तस्योरुवेगोन्मतिताः पादपा पुष्पशालिनः निपेतुर्भूतले रुग्णाः शक्रायुधहता इव गन्धरोदरसंस्थानां पीडितानां होजसां सिंहानां निनदो भीमो नभोऽभिन्दन् इशुश्रुवे। सत्तव्याविद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यसमुत्पेतुः सकसाधरणीतराद् अधिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः। निपीडितशिरोग्रीवा विवेष्टन्तमहायः किन्नरोरगगन्धर्वयक्षविद्याधरात्तता पीडितं तं न गब्बरं त्यक्त्वा गगनमास्थिताः। स च भूमिद्धरश्रीमान् बलिना तेन पीडितः स्ववृक्षशिखरोद् तग्र प्रविवेशरसातलं तस योजनविस्तार त्रिंशद्योजनमुच्छ्रितः। धरण्यां समतां जातः स बभूव दरातरः। सलिलङ्ग
ईशुर्भीमं सलीलं लवनार्णवं कल्लोलाश्पालवेलान्तम् उत्पपादनभो हरिः धरण्यां समतां यातः स भूव धराधरः सल्लङ्गयिषुर्भीमं सलीलं लवनार्णवं कल्लोलाश्पालवेलान्तम् उत्पपात नभो हरिः ध्याचे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिकायां निदान्तरकाण्डे प्रतिप्रयाणोत्पतनं नाम षट्पञ्चाशसर्गः।